पवित्रः पवित्रो वा सर्वावसङ्गतो विवा या सुमिरेत् पुण्डरीकाक्षं सवाद्याभ्यन्तरातुतिः ॐ पुण्डरीकाक्षः पुनातु ॐ पुण्डरीकाक्षः पुनातु ॐ पुण्डरीकाक्षः पुनातु ॐ पवित्रे सो वैष्णव्यो सवितुर्वः प्रसव उत्पुनामचिद्रेण पवित्रेण सूर्यस्य रसभिः तस्य ते पवित्रपते पवित्रपूतस्य यत्कामः पुणे दशकेयम् ॐ स्वस्ति न इन्द्रो वृद्धशवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तारिख्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु ॐ आकृष्टेन रजसा व्रतमानो निवेशयन् अमृतं मृत्यञ्च हिरण्ययेन सविता रथेन देवो याति भुवनानि पश्यन् ओम श्री सूर्य नारायणाय नमः ओम चंद्रमा मनसो जात चक्षुः सूर्यो अयायत श्रोतद्वायुश्च प्राण च मुखादग्निरयायत ओम धूप दीपाय नमः ओम जजाग्रतो दूरमुदेति देवं तदु सुप्तस्य तथैवेति दूरंगमं ज्योतिकां ज्योतिरेकं तन्मे मनः शिव संकल्पमस्तु।